पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। तर्हि गतसप्ताहे वयं तत्र अहम् उक्तवान् आसम् काव्यकथां पठित्वा आगच्छन्तु इत्युक्ते द्वितीयपाठे तत्र यः भागः अस्ति काव्यकथायाः तं भागं पठित्वा आगच्छन्तु इति मन्त्रालोचनम् इति पठितवन्तः वा? अहं न हा, पठितवती महोदय, अस्तु क्षम्यताम्। एवं कुर्मः। तत्र इदानीं अत्र समयः 10:28 अस्ति। सो एवं प्रायः 7 निमिषाः पर्याप्ताः इति चिन्तयामि। 7 निमिषेषु पठित्वा तत्र प्रश्नाः अपि सन्ति, लघुप्रश्नाः, तेषाम् उत्तराणि अपि लिखन्तु। सो पठन्तु, उत्तराणि तु हस्तेन लिखन्तु, अस्तु वा? तत् अस्तु कुर्वन्तु। महोदय। पेज् नम्बर् 31 पुस्तके यदि एवं पुस्तकं नास्ति तर्हि द्वितीयपुस्तके काव्यकथा, तत्र पञ्चमः अंशः द्वितीयपुस्तके। अस्तु अस्तु सो काव्यकथायाम् इदानीं वयं काव्यकथां पठितवन्तः मन्त्रालोचनमिति। तत्र श्रीकृष्णः तस्य कृते सन्दिग्धपरिस्थितिः इत्युक्ते किं करणीयम् इति। तत्र तेन कार्यद्वयं करणीयमस्ति। एकं तु शिशुपालस्य वधः करणीयः, अनन्तरं वधः करणीयः, अनन्तरं तत्र युधिष्ठिरः अपि आहूतवान् अस्ति। अनन्तरं युधिष्ठिरः एकरीत्या कृष्णम् एवमेव न आहूतवान्। तत्र कौरवाः अन्येपि आगच्छन्ति, तद् राजसूययागः सम्यक् भवति वा न वा तदर्थमेव भवान् आगच्छति चेत् वरम् इत्यर्थे तम् आहूतवान् अस्ति, एकरीत्या रक्षणार्थम् अपि। आह्वानं तु अस्ति, परन्तु मुख्यतया सः भीतः। इदानीं किं करणीयं? तत्र शिशुपालस्य दुष्ट तत्र दुष्टकार्याणि तु अधिकानि जायमानानि सन्ति। तस्य निग्रहणं करणीयं वा अथवा अत्र राजसूययागं गत्वा युधिष्ठिरस्य साहाय्यं करणीयं वा इति सन्दिग्ध। तदर्थमेव सः तस्य अग्रजः बलरामः, अनन्तरं तस्य मन्त्री भवति उद्भवः इति, ज्ञानवृद्धः सः, इत्युक्ते ज्ञानेन सम्यक् एतादृशविषयेषु सः सम्यक् अवगच्छति इति कृत्वा ताभ्यां सह मन्त्रालोचनं करोति। कः? श्रीकृष्णः। तद् अस्मिन् भागे अस्ति। अनन्तरं तत्र सामान्यप्रश्नाः सन्ति, भवन्तः उत्तरं दत्तवन्तः। अधुना षष्ठः अंशः अन्वयरचना इति। तत्र तु यथा अहम् उक्तवान् भगवद्गीतातः उद्धृताः त्रयः श्लोकाः सन्ति अस्मिन् अंशे। वयं तत्र अन्वयरचना कथं भवति इति वयं पश्यामः। तत्र पूर्वं वयं ज्ञातवन्तः अन्वयरचना कथं करणीयमिति। प्रथमं तु श्लोकः, अनन्तरं पदच्छेदः, अनन्तरं पदपरिचयः इति अहं वदामि। तदनन्तरं तत्र पदपरिचयसमये एव प्रतिपदं कीदृशं पदम् इति लिखन्तः तत्र किञ्चन तत्र लघुकोष्ठकं निर्मीय तत्र योजयामः इति। लघुकोष्ठकं नाम किं? तत्र प्रथमा विभक्तिः इति। तत्र तत्र भवतां तत्र लेखनपुस्तके तत्र किं कुर्वन्तु? प्रथमं तु वन् रो लिखन्तु। तत्र प्रथमं तु कालम् वैस् लिखन्तु। प्रथमकालं मध्ये प्रथमाविभक्त्यन्तानि पदानि। सो तत्र अधुना तु सर्वं लेखितुं न शक्नुमः। तदर्थमेव प्र डाट् वि डाट् प इति लिखन्तु। इत्युक्ते प्रथमाविभक्त्यन्तानि पदानि इति तत्र अर्थः। अस्तु वा? शार्ट् फार्म् प्र वि प इति। अस्तु वा? तथैव द्वितीयकालं तस्य टैटल् भवतु, हेडर् भवतु द्वि वि प इत्युक्ते द्वितीया विभक्त्यन्तानि पदानि इति। अस्तु वा?
अनन्तरं तत्र तत्र प्रथमाविभक्त्यन्तानि पदानि इत्युक्ते कर्तृपदम् इत्यादिकं तत्र द्वितीयविभक्त्यन्तानि पदानि इत्युक्ते तत्र कर्मपदं तद् भवति तत्र अनन्तरं तत्र तदनन्तरं प्रायः तृतीयविभक्त्यन्तानि पदानि ट्रु वि प इति लिखामः अनन्तरं चतुर्थे अ वि प इत्युक्ते अन्यविभक्त्यन्तानि पदानि सो प्रथमाविभक्त्यन्तानि पदानि द्वितीयविभक्त्यन्तानि पदानि तृतीयविभक्त्यन्तानि पदानि चतुर्थे स्तम्भे अन्यविभक्त्यन्तानि इत्युक्ते षष्ठी पंचमी चतुर्थी सप्तमी सम्भो इत्यादिकं तत्र भवतु सम्बोधना भवति चेत् प्रथमाविभक्त्यन्तानि तत्र योजयामः अस्तु वा अनन्तरं तत्र तत्र अव्ययानि इति तत्र कृदन्तेतर अव्ययानि इति लिखामः तत्र कृदन्तेतर अव्ययानि इति लिखामः इत्युक्ते तत्र उदाहरणं दृष्ट्वा इति अस्ति दृष्ट्वा इति कृदन्तपदम् अव्ययं परन्तु दृष्ट तत्र सो कृदन्तेतरं नाम अपि च एव इत्यादीनि अव्ययानि तत्र लिखामः कृदन्तेतर अव्ययानि कृदन्तेतराणि कृदन्तेतराणि इतराणि कृदन्तेतराणि अव्ययानि कृ अ इति लिखामः अस्तु वा अनन्तरं कृदन्त अव्ययानि अनन्तरं कृदन्तानि इति लिखामः कृदन्तानि मीन्स् तत्र सर्वम् आगच्छति दृष्ट्वा अपि आगच्छति गतवान् इत्यपि आगच्छति सत्यं दृष्ट्वा इति अव्ययं गतवान् इति अव्ययं नास्ति परन्तु तत्र लिखामः अस्तु वा एकरीत्या तत्र क्रियासूचकानि पदानि इति लिखामः तत्र एकरीत्या अहं चिन्तयामि तत्र अन्तिमकालं मध्ये क्रियासूचकानि इत्येव भवन्तु तत्र क्रियापदमपि भवति तत्र अस्तु वा तेन क्रियापदमपि भवति कृदन्तानि अपि भवन्ति तत्र द्वयमपि भवति एकक्षणं तत्र अहं पूर्वम् एकं किमपि कृतवान् आसं तत्र पश्यामि तत्र कथम् अस्ति इति अत्र किञ्चित् रेकार्डिङ्ग्स् अहं किञ्चित् शेर् करोमि तत्र एतत् सर्वं भवति अस्तु वा योजयामः पूर्वं कृतवान् आसं तेन द्रष्टुं शक्नुवन्ति वा तत्र पूर्वं तु तत्र एतद् भवति स्म कश्चित् वर्गः पूर्वं श्रीरामोदन्तमिति तन्निमित्तम् अन्वयार्थं पदविभागकोष्ठकम् इति अस्ति तत्र अन्वयार्थं पदविभागकोष्ठकम् इति अत्र अस्ति अस्तु वा द्रष्टुं शक्नुवन्ति टैटल् so tatra if you look at the tatra prathama row सः श्लोकं तथा लिखामि अत्र श्लोकः कः इति अनन्तरम् अहं तत्र टु मेक् इट् सिम्पल् अहं किम् उक्तवान् आसं प्रथमविभक्त्यन्तानि पदानि वन् कालं प्रथमकालं मध्ये द्रष्टुं शक्नुवन्ति वा एतद् आं महोदय आम् आम् अस्तु प्रायः इतोपि द्रष्टुं इदानीम् इतोपि सम्यक् अस्ति किल अस्तु अनन्तरं द्वितीयविभक्त्यन्तानि सेकेण्ड् कालं मध्ये अस्तु वा अनन्तरं तृतीयकालं मध्ये अन्यविभक्त्यन्तानि इत्युक्ते तृतीय न आवश्यकं सो तृतीय अपि अत्रैव भवतु सो किमर्थम् इत्युक्ते मुख्यतया क्रियापदं कर्तृपदं कर्मपदं तदपेक्षितं किल अन्यत् किमपि न आवश्यकं तदर्थमेव वयम् अन्यविभक्त्यन्तानि अत्र लिखामः सो प्रथमविभक्त्यन्तानि द्वितीयविभक्त्यन्तानि अन्यविभक्त्यन्तानि अनन्तरं कृदन्तेतर अव्ययानि इति लिखामः यानि अव्ययानि कृदन्तानि न सन्ति तानि लिखामः अनन्तरं क्रियासूचकानि इति लिखामः क्रियासूचकानि इत्युक्ते क्रियापदमपि भवति कृदन्तपदानि अपि तत्र भवन्ति अवगतम्
आम् किमर्थं? हा वदामि वदामि तत्र तेन किं भवति उदाहरणम् अत्र स्टाप् करोमि तद् क्रियासूचकम् इत्युक्ते किं क्रियां सूचयति इति अर्थः क्रियापदं भवति गच्छति क्रियां सूचयति गतवान् क्रियां सूचयति गत्वा क्रियां सूचयति गत्वापि क्रियां सूचयति एकरीत्या क्रियासूचकानि इत्युक्ते क्रियापदानि अपि भवन्ति कृदन्तानि अपि भवन्ति इति अर्थः तत् अवगतम् अवगच्छन्ति वा अवगतं महोदय, परन्तु अन्वयरचनार्थं विषये क्रिया क्रिया क्रियासूचकपदानि क्रियापदं नास्ति खलु? अदर् वे तत्र क्रियासूचकानि इत्युक्ते क्रियापदानि तत्र अन्तर्भवन्ति क्रियापदानि इत्युक्ते क्रियापदानि क्रियासूचकानि न तु सर्वाणि क्रियासूचकानि क्रियापदानि न सन्ति सर्वाणि क्रियापदानि क्रियासूचकानि अस्तु सर्वाणि क्रियापदानि क्रियासूचकानि परन्तु सर्वाणि क्रियासूचकानि क्रियापदानि न उदाहरणं दृष्ट्वा इति अस्ति तद् क्रियासूचकं परन्तु क्रियापदं नास्ति पश्यति इति क्रियापदम् अस्ति क्रियासूचकमपि अस्ति ओके सो क्रियासूचकपदं क्रियापदम् अस्ति उक्तवान् खलु उदाहरणम् एकवारं वदतु कृपया सो प्रथमं लिखतु अहं वदामि लिखतु भवती अपि लिखतु माधवी भगिनी सर्वाणि क्रियासूचकानि क्रियापदानि प्रथमः अंशः सर्वाणि क्रियासूचकानि पदानि क्रियापदानि भवन्ति सर्वाणि क्रियासूचकानि इत्युक्ते क्रियां सूचयति तत् एकनिमिषं महोदय सर्वाणि क्रियासूचकानि क्रियापदानि इति प्रथमवाक्यं परन्तु वाक्यं सम्पूर्णतया मा अवसानं तत्र मा ददातु कामा कृत्वा तस्य अधः परन्तु सर्वाणि क्रियापदानि अहं किम् उक्तवान् किमपि न मम दोषः किमर्थं तदेव महोदय क्रियासूचकानि क्रियापदानि नास्ति खलु सर्वाणि क्रियापदानि क्रियासूचकानि अहं रिवर्स् कृतवान् सर्वाणि क्रियापदानि क्रियासूचकानि सत्यम् इदानीम् अवगच्छामि किं मम दोषः कः इति तत्र रिवर्स् कृतवान् आसम् सर्वाणि क्रियापदानि क्रियासूचकानि सन्ति परन्तु सर्वाणि क्रियासूचकानि क्रियापदानि न भवन्ति इदानीम् अवगतवान् भवत्याः सन्देहः किमर्थम् आगतः इति सर्वाणि क्रियापदानि क्रियासूचकानि परन्तु सर्वाणि क्रियासूचकानि क्रियापदानि न भवन्ति उदाहरणं गच्छति पश्यति एतादृशानि क्रियापदानि एतानि सर्वाणि क्रियासूचकेषु अन्तर्भवन्ति अस्तु वा क्रियासूचकम् इत्युक्ते न केवलं क्रियापदानि प्लस् क्रियापदेतराणि अपि भवन्ति उदाहरणं क्रियापदानि इत्युक्ते गच्छति पश्यति इत्यादिकं क्रियापदेतराणि इत्युक्ते दृष्ट्वा गतवान् गन्तुं गतः गच्छन् इत्यादीनि परन्तु तानि क्रियापदानि न सन्ति परन्तु तानि अपि क्रियासूचकानि भवन्ति अस्तु वा आम् शीतल भगिनी महोदय मम प्रश्नः सपोज गतवान् अस्ति खलु गतवान् क्रियासूचकपदं परन्तु वाक्ये अस्ति चेत् गतवान् अस्ति विल् बिकम् अस्ति क्रियापदं भवति खलु सत्यं परन्तु तत्र सत्यं परन्तु गतवान् इति तत्र धातुः अस्ति किल गम् इति धातुः सो तत्र गतिक्रियां सूचयति क्रियामेव सूचयति सः किं कृतवान् अस्ति इति भवति तत्र
सो गतवान् इति वक्तव्यं भवति। सो तदर्थमेव तद् क्रियासूचकमिति वयं वदामः। अस्तु वा? वयं कुर्मः एतद् यदा वयम् अन्वयं कुर्मः तदा अवगच्छामः। अस्तु वा? सो पुनः अहं दर्शयामि अत्र किं तत्र बेसिकली idea is to make the table shorter. तत्र इदानीं भिन्नानि पदानि सन्ति, परन्तु मुख्यतया तत्र कति विभागाः भवन्तु पदानाम् इति तत्र। सो तदर्थमेव अहं वदामि प्रथमाविभक्त्यन्तानि इति एकः विभागः, द्वितीयाविभक्त्यन्तानि इति द्वितीयविभागः, अन्यविभक्त्यन्तानि इति तृतीयविभागः, कृदन्तेतर अव्ययानि इति चतुर्थः, अनन्तरं क्रियासूचकानि इति यत्र क्रियापदानि भवन्ति अन्यक्रियासूचकानि इत्युक्ते क्रियापदेतराणि अपि पदानि तत्र योजयामः, कृदन्तानि बेसिकली। तेन एतत् सर्वम् आगतम्। एकरीत्या वयं तत्र किं वदामः, मुख्यतया तत्र नामपदं क्रियापदम् इति वदामः। सो नामपदम् इत्युक्ते किं? नामपदं नाम तत्र विभक्तिरूपाणि भवन्ति तत्र किल सामान्यतया नामपदम् इत्युक्ते। सो इत्युक्ते तत्र सप्त विभक्तिषु पदानि भवन्ति, परन्तु वयं किं कुर्मः, तत्र सप्त विभक्तिनामपि यत् लिखामश्चेत् 7 कालम्स् आवश्यकानि, परन्तु तद् न आवश्यकं। किमर्थम् इत्युक्ते सर्वेषु श्लोकेषु सर्वविभक्त्यन्तानि पदानि न भवन्ति किल। तदर्थमेव मुख्यं यदस्ति प्रथमाविभक्त्यन्तानि मुख्यं तत्र पदानि तद् मुख्यं भवति, तदेव कर्तृपदं। तथैव कर्मपदं मुख्यं भवति, अन्यानि एकत्र योजयामः। तेन सप्तविभक्तयः सन्ति, परन्तु तत्र प्रथम द्वितीय अन्य इति लिखामः। अस्तु वा? तद् कालं त्रयम् अभवत्। तद् नामपदानि सर्वाणि तत्र आगच्छन्ति। अव्ययानि अपि नामपदानि एव, परन्तु अव्ययानि किमर्थम् अत्र कृदन्तेतर पदानि इत्युक्ते कोऽपि अत्र उदाहरणमस्ति वा महोदय? वदामि। इदानीं पश्यन्तु, नामपदं क्रियापदम्। अस्तु वा? नामपदम् इत्युक्ते किं? तत्र विभक्तयः भवन्ति, विभक्तिरूपाणि भवन्ति। विभक्तयः इत्युक्ते किं? सप्तविभक्तयः, प्रथमा द्वितीया तृतीया इति। सो वयं श्लोकः अस्ति, श्लोके प्रथमविभक्त्यन्तानि पदानि कानि? तद् कर्तृपदं, सामान्यतया कर्तृपदम् अथवा कर्तृपदस्य विशेषणं किमपि भवति। तत् द्वितीयविभक्त्यन्तानि पदानि कानि? सामान्यतया कर्मपदं, तदेव कर्मपदं द्वितीयविभक्त्यन्तानि। अनन्तरम् एवमेव लिखामश्चेत् we have to have 7 columns, प्रथमा द्वितीया तृतीया चतुर्थी पंचमी. It becomes too much. It's almost like श्लोकः इव भवति. We want to compress it. So तदर्थमेव प्रथमाविभक्त्यन्तानि, द्वितीयाविभक्त्यन्तानि, अन्यविभक्त्यन्तानि। किमर्थम् इत्युक्ते मुख्य अहं कदाचित् एतद् उदाहरणं वदामि। तपस्वाध्याय निरतं तपस्वी वाग्विदां वरम् इति प्रथमः श्लोकः। तत्र मूल अर्थः कः? वाल्मीकिः नारदं पृच्छति इत्येव। तत् पृच्छति इति क्रियापदं, नारद वाल्मीकिः इति कर्तृपदं, नारदम् इति कर्मपदं, तावदेव। अनन्तरं सः तु वाल्मीकिः तु कविः, वयं तु एवं लिखामः, परन्तु सः तु तथा न लिखति। तथा लिखति चेत् रामायणं न भवति। तदर्थमेव सः किं करोति, तत्र अन्यविशेषणानि इत्यादिकं तपस्वाध्याय निरतं तादृशः नारदः इति। वाग्विदां वरं वाग्विदां तेषु, अनन्तरं मुनिपुङ्गवं तादृशं नारदं तपस्वी वाल्मीकिः पृष्टवान् इति तत्र लिखति, विशेषणानि योजयति। सो वयं किं कर्तुम् इच्छामः, तं श्लोकं स्वीकृत्य तत्र प्रथमाविभक्त्यन्तानि कर्तृपद सूचकानि पदानि कानि, कर्मपदसूचकानि पदानि कानि इत्युक्ते द्वितीयविभक्त्यन्तानि, अन्यविभक्त्यन्तानि कानि, कालं त्रयम् अभवत्। इदानीम् अव्ययानि अपि नामपदमेव तत्र, परन्तु विभक्ति नास्ति। तदर्थमेव तन्निमित्तं
सेपरेट् कालं कुर्मः इति अव्ययानि। परन्तु अव्ययानि अपि द्विधा भवन्ति। द्विधा इत्युक्ते किं? कानिचन अव्ययानि च, अपि इत्यादीनि निपातानि इति, निपाताः इति वदामः। इत्युक्ते तथैव ते शब्दाः सन्ति तत्र, अन्यत् किमपि न भवति। उदाहरणं च इति मूलतया च इत्येव तत्र, इत्युक्ते अस्माकं पूर्वजाः तेषां मुखतः छ इति आगतं, तथा इति। अनन्तरं पाणिनिः किं करोति? तेषां निपातानां कृते अव्ययसंज्ञा इत्यादिकं कृत्वा तानि अपि नामपदानि इति तत्र व्याकरणे तत्र सूचयेत्। अस्तु वा? परन्तु वयं किं कुर्मः? अव्ययानि सेपरेट् कुर्मः। किमर्थमित्युक्ते विभक्तिरूपाणि न सन्ति इति तत्र। किमर्थमित्युक्ते अस्माकं कालं हेडर् किम् अस्ति? प्रथमा विभक्त्यन्तानि इति अस्ति। तत्र च इति न गच्छति। द्वितीयविभक्त्यन्तानि इति द्वितीयकालम् अस्ति, तत्र न गच्छति। अन्यविभक्त्यन्तानि इति अस्ति, तत्रापि न गच्छति। इत्युक्ते विभक्ति तत्र नास्ति, तदर्थमेव अव्ययमिति। परन्तु अव्यये अपि द्विधा भवति, निपाताः च, अपि, एव इत्यादीनि। अनन्तरं तत्र कृदन्तरूपाणि अपि अव्ययानि भवन्ति, कृत्वा, दृष्ट्वा इत्यादीनि अपि। तदर्थमेव अहं किं वदामि? कृदन्तेतर अव्ययानि इति लिखामः इति वदामि। इत्युक्ते दृष्ट्वा इति तत्र न आगच्छति इन् दट् कालम्, औट्सैड्। तदर्थं वा? कृदन्तेतर नौ कृदन्तेतर अव्ययानि तत्र, इत्युक्ते तदा इदानीं कृदन्तानि सन्ति। कृदन्तानि वयं तत्र केवलं कृदन्तानि इति वदामः, पुनः कालम् इतोपि एक्स्ट्रा कालं भवति। कृदन्तानि एकं कालं, क्रियापदानि इति एकं कालं भवति। कंबाइन् कुर्मः, तेन क्रियासूचकानि इति भवन्ति। यत्र तद् अवगच्छन्ति वा मम लाजिक्? इत्युक्ते कोऽपि श्लोकः भवतु, कोऽपि श्लोकः भवतु, तस्मिन् श्लोके यावन्ति पदानि भवन्तु, चिन्ता नास्ति। दट् केन् बि कैटगराइज्ड इन्टु दिस् 5, तावदेव, मिनिमल् 5 इति तत्र। अवगतम्? यत्किमपि पदम्, उदाहरणं तद्धितान्तम् इति वदन्ति। तद्धितान्तं नाम किं? नामपदं। नामपदं नाम किं? विभक्तिरूपाणि। विभक्तिरूपाणि न सन्ति वा? अव्ययं, तावदेव। अवगतम्? धातुः भवति, धातुः भवति चेत् तस्य कृते द्विधा तत्र गतिः। एका गतिः क्रियापदम्, अन्या गतिः कृदन्तं। तत्सर्वं क्रियासूचकेषु भवति। देन् प्रश्नः आगच्छति, सनाद्यन्त्याः इति सन्ति किल, तद् किं? सनाद्यन्त्याः इत्युक्ते सन्नन्तपदानि इत्यादीनि, तदपि अत्रैव आगच्छन्ति। क्रियापदरूपेण भवति चेत्, क्रियासूचकरूपेण भवति चेत् क्रियासूचकेषु, नामपदं भूत्वा तत्र किं वदामः, विभक्ति तत्र रूपं प्राप्नुवन्ति चेत् त्रिषु कालं तत्र स्तम्भेषु भवन्ति। अव्ययं भवति चेत् पुनः कृदन्त प्रति गच्छति, तावदेव। अवगतम्? यत्किमपि यः कोऽपि श्लोकः भवतु, तत्र यावन्ति पदानि भवन्तु, वयम् एतेषु 5 स्तम्भेषु तत्र पदानि डिनोट् कर्तुं शक्नुमः, लेखितुं शक्नुमः, अङ्कयितुं शक्नुमः। शीतल भगिनी, प्रश्नः अस्ति वा इतोपि? అంటే మహోదయ తద్దిదాంతాన్ని किमपि उक्तवान् किमपि उक्तवान् खलु, तद्दितान्तानि सनाद्यन्तानि, तानि पदानि अहं न जानामि, सो कथं? चिन्ता मास्तु, अहं स्मः किल, कुर्मः वयं तत्र वदामि। सो तद्धितान्तं नाम जनकः जानकी, जानकी इति तद्धितान्तं। जनकः इति पदमस्ति, ततः जानकी इति पदमागतं, तद् तद्धितान्तं। भारतं भारतीयः, मम मदीयम्, एतत् सर्वं वयं पश्यामः, चिन्ता मास्तु तत्र। इत्युक्ते तद्धितान्तानि नामपदानि, तदर्थमेव प्रथम 3 कालम्स् मध्ये भवन्ति। सनाद्यन्तानि इत्युक्ते तत्र तु अन्ये केचन प्रत्ययाः सन्ति,
ते तत्र केचन प्रत्ययाः धातूनाम् अनन्तरम् आगच्छन्ति, केचन प्रत्ययाः पूर्वं नामपदम् आसीत् इत्युक्ते प्रातिपदिकं तद् अनन्तरम् आगच्छन्ति, केचन नामपदम् अनन्तरमपि आगच्छन्ति, तत्र धातोः अनन्तरमपि आगच्छन्ति, तथा केचन सन्ति सनाद्यन्ताः इति सनादयः इति वदामः। ते प्रत्ययाः 12 तत्र सन्ति, 12 सनादयः प्रत्ययाः सन्ति। तत्र एकं तु वयं द्वयं बहु सम्यक् रीत्या जानीमः वयं, सन् इति प्रत्ययः। सन् प्रत्ययविषये वयं पिपासा, बुभुक्षा, जिज्ञासा इत्यादि पदानि वयं जानीमः किल। अथातो ब्रह्म जिज्ञासा, ज्ञातुमिच्छा जिज्ञासा, पातुमिच्छा पिबति पातुमिच्छति जलं पिपासा, खादितुमिच्छति बुभुक्षा, तथा तादृशपदेषु सन् इति प्रत्ययः अस्ति। सन् इत्युक्ते सन् इति कश्चित् प्रत्ययः, इच्छार्थे सन् इति, इच्छार्थे सन्। तो सन् इति कश्चित् प्रत्ययः आगच्छति, तेन किं भवति तत्र एक्चुअली तत्र आरंभे तद् क्रियापदं भवति। सः खादितुम् इच्छति, तेन तत्र भोक्तुम् इच्छति, बुभुक्षते इति तत्र भवति। ततः बुभुक्षा इति तत्र कृदन्त, एक्चुअली बुभुक्षा इति कृदन्तरूपम् एकरीत्या, सन्नन्तरूपं कृदन्तरूपं, बुभुक्षते इति क्रिया। यत्किमपि भवतु, मम कथनम् एवमस्ति। श्लोकः, श्लोके यावन्ति पदानि भवन्तु तावन्ति पदानि वयं सर्वाणि एतेषु 5 स्तम्भेषु तत्र सूचयितुं शक्नुमः। प्रथमविभक्त्यन्तानि पदानि, द्वितीयविभक्त्यन्तानि पदानि, अन्यविभक्त्यन्तानि पदानि, कृदन्तेतर अव्ययानि, क्रियासूचकानि। अस्तु वा? इदानीं पश्यामः तत्र। सो प्रथमश्लोकः माधवी भगिनी भवती पठति वा? दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। अस्माभिः किं करणीयं? केवलं यथा श्लोकं द्रष्टुं शक्नुमः तथैव कवर् कुर्वन्तु। कृत्वा पदच्छेदं कुर्मः। शीतल भगिनी भवती करोति वा? प्रथमार्धस्य दृष्ट्वा एकैकं पदं वदतु। दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनः तदा आचार्यम् उपसङ्गम्य राजा वचनम् अब्रवीत्। सम्यक्। इदानीं किं कुर्मः? अस्माकं तत्र 5 कालम् अस्ति किल, तत्र गच्छति वा एकैकं मध्ये पश्यामः। अस्तु वा? दृष्ट्वा इति अस्ति। सरोजा भगिनी भवती वक्तुं शक्नोति वा? प्रयत्नं करोमि महोदय। भवती वक्तुं शक्नोति वा इति, वक्तुमपि प्रयत्नः करणीयः वा? न किञ्चित् क्लेशः अस्ति मम सङ्गणके। सङ्गणके किञ्चित् मम ध्वनि सम्यक् नास्ति। श्रूयते वा महोदय? श्रूयते, सम्यक् श्रूयते इदानीं। अस्तु अस्तु। सो दृष्ट्वा इति अस्ति। दृष्ट्वा इति कीदृशं पदं सरोजा भगिनी? क्रियासूचकं। क्रियासूचकम्। इट् गोस् टु द लास्ट् वन्। तत्र दृष्ट्वा इति सत्यम् अव्ययम् अस्ति, परन्तु क्रियासूचकं। तत्र त्वा इति कृत् प्रत्ययः दृष्ट्वा इति क्रियासूचके गच्छति। अस्तु वा? माधवी भगिनी तु अव्ययमस्ति। कृदन्तेतर अव्ययम् अस्ति, तद् वक्तव्यम्। कृदन्तेतर अव्ययम्। चतुर्थे कालं। सो वयं किं कुर्मः इदानीं? 1 2 3 4 5 अस्ति किल, एवं दर्शयामः। 1 2 3 तथा वदामः। अस्तु वा? शीतल भगिनी पाण्डवानीकम्। अहं चिन्तयामि प्रथमा विभक्ति। तत्र तु द्वितीया विभक्ति अस्ति। पाण्डवानीकं पश्यामः वयं। पाण्डवानीकम् इति द्वितीया विभक्त्यन्तानि पदानि तत्र योजयामः। अस्तु वा?
तथैव व्यूढमपि तत्र भवति अस्तु वा व्यूढमपि द्वितीया विभक्त्यन्तानि अस्तु वा दुर्योधनः तत्र कुत्र गच्छति प्रथमा विभक्ति प्रथमा प्रथमा विभक्ति विभक्ति प्रथमा विभक्त्यन्तानि सो 5 कॉलम्स भवती दृष्टवती वा सरोजा भगिनी यत् अहं आं पूर्वं महोदय दत्तवान्? आम् अस्तु तदा तदा इति किम् कृदन्तेतर अव्यय अव्ययम् कृदन्तेन अव्ययम् कालं 4 कालम् आचार्यं द्वितीया विभक्ति द्वितीया विभक्ति द्वितीया विभक्त्यन्तानि अस्तु वा उपसंगम्य कृदन्तेतर अव्ययम् उपसंगम्य क्रियासूचकानि क्रियासूचकम् उपसंगम्य तदर्थमेव अस्तु वा राजा राजा अत्र प्रथमा विभक्ति प्रथमा विभक्त्यन्तम् अस्तु वा वचनं द्वितीया विभक्ति द्वितीया विभक्ति अब्रवीत् क्रियापदम् क्रियासूचक अवगतं सी एव्रिथिंग वेंट इन ऑल द 5 तत्र किमपि न अवशिष्टं तत्र अस्तु वा तो इदानीं किं भवति एतेन किं जातं प्रथमम् एतत् करणीयम् इत्युक्ते ईच कालं तत्र एकैकं पदं तत्र लेखनीयं तत्र उदाहरणं कथं भवति तत्र उदाहरणम् एवं कुर्मः मनसि एव कालं भवतु अस्तु वा अस्माकं तेन किं भवति दृष्ट्वा प्रथमकालं पञ्चमकालं सम्यक् तदनं तु चतुर्थ पाण्डवानीकं द्वे व्यूढं तत्र द्वितीयकालं मध्ये द्वितीयं पदं तत्र दुर्योधनः प्रथमकालं मध्ये प्रथमं पदं तदा तत्तु चतुर्थे द्वितीयं पदं तदा इति किमर्थं तु अस्ति एव तत्र अनन्तरम् आचार्यं तत्र तु तृतीयं पदं भवति द्वितीयकालं मध्ये किमर्थं पाण्डवानीकम् अस्ति व्यूढमस्ति आचार्यम् इति तृतीयं पदं तत्र उपसंगम्य इति तत्र दृष्ट्वा इति अस्ति तदनन्तरं गच्छति क्रियासूचकम् अनन्तरं राजा दुर्योधनः इति अस्ति किल तस्य अधः भवति वचनम् इति अस्ति तदपि आचार्यम् इति अस्ति किल तदनन्तरम् आगच्छति अब्रवीत् इति दृष्ट्वा अनन्तरम् उपसंगम्य तस्य अधः आगच्छति एकरीत्या व्यूढम् इति अस्ति किल तत्रापि क्रियासूचकमेव भवति परन्तु वयं तु नामपदत्वेन स्वीकुर्मः तत्र द्वितीया विभक्त्यन्तानि पदानि अस्तु वा किमर्थमिति अनन्तरं वदामि तत्र प्रश्नः आगच्छति गतवन्तं गतवता इत्यादिकं भवति चेत् किं कुर्मः कुत्र स्वीकुर्मः इति प्रश्नः आगच्छति सो वदामि तत्र यदा तदा सः सन्दर्भः आगच्छति वदामः अस्तु सो इदानीं किं करणीयमस्ति क्रियासूचकानि सन्ति किल तद् द्रष्टव्यम् अस्माभिः तत्र तेषु क्रियापदं किम् अब्रवीत् अब्रवीत् एकमेव क्रियापदम् एकं क्रियापदम् इत्युक्ते किम् एकमेव वाक्यम् इति अर्थः अस्तु वा सो तर्हि अब्रवीत् इति अस्ति अब्रवीत् इति अस्ति प्रथमप्रश्नः कः अब्रवीत् इत्येव प्रश्नः कः वदति इति एव कः वदति दुर्योधनः दुर्योधनः वदति कीदृशः दुर्योधनः राजा दुर्योधनः राजा दुर्योधनः किं वदति राजा दुर्योधनः वचनं वदति सेकेंड कालं गन्तव्यं किं वदति इत्युक्ते तद् राजा दुर्योधनः वचनम् अब्रवीत् एकरीत्या अत्र एकमेव वाक्यं सरलं वाक्यं नाम दुर्योधनः वचनम् अब्रवीत् इति भवति तत्रापि किमस्ति अब्रवीत् इति ब्रूहि इति धातुः सः धातुः द्विकर्मकः इत्युक्ते कर्मपदद्वयं भवति इत्युक्ते किम् अब्रवीत् कम् अब्रवीत् इत्यपि भवति दुर्योधनः वचनं कम् अब्रवीत् अथवा कम् वचनम् अब्रवीत्
आचार्यम् आचार्यम् इति भवति अस्तु वा तदेव मूलवाक्यं दुर्योधनः एकनिमिषं आ- महोदय हा। कीदृशः दुर्योधनः राजा न दुर्योधनः अनन्तरम् पुनः तत्र गच्छामः इदानीं तु केवलं मूलं वाक्यं किम् इति मूलं वाक्यं नाम किं क्रियापदं कर्तृपदं कर्मपदं तदेव मूलं वाक्यम् इति अहं वदामि अस्तु वा अब्रवीत् कर्मपदस्य प्रश्नः कः दुर्योधनः किम् अब्रवीत् प्रथमं तु अब्रवीत् कः अब्रवीत् दुर्योधनः अब्रवीत् दुर्योधनः कम् अब्रवीत् एक्चुअली प्रथमं तु अहं किम् इति पृष्टवान् तद् सम्यक् नास्ति कं पृष्टवान् किमर्थमित्युक्ते यदा कदापि वयं पृच्छामः वदामः तदा तु कं वदामः इति भवति अनन्तरमेव किं वदामः इति भवति किमर्थमित्युक्ते वद इति धातुः ब्रू इति धातुः इत्यादयः धातवः तत्र द्विकर्मकाः सन्ति इत्युक्ते कर्मपदद्वयं तत्र भवितुम् अर्हति सो तदर्थमेव दुर्योधनः अब्रवीत् दुर्योधनः आचार्यम् अब्रवीत् दुर्योधनः आचार्यं वचनम् अब्रवीत् इत्येव तत्र मूलं वाक्यं सामान्यं छायम् इदानीं तत्र मसाला योजयामः अन्यानि पदानि अस्तु वा अवगतम् सो तेन तत्र राजा इति अस्ति सो तद् राजा इति कुत्र गच्छति कीदृशः दुर्योधनः इति कीदृशः दुर्योधनः आचार्यं वचनम् अब्रवीत् तत्र एतदपि भवति तत्र आचार्यमिति अस्ति किमपि करोति तत्र सः आचार्यम् उपसंगम्य इति अस्ति सो एकरीत्या अब्रवीत् इति क्रियापदं तेन सह आचार्यमिति न अन्वेति एकरीत्या परन्तु अत्र तथा अहम् यदि वयं किमपि लिखामः कम् अब्रवीत् इति प्रश्नः आगच्छति आचार्यम् एकरीत्या आचारम् उपसंगम्य पुनः तमेव वदति किल उदाहरणम् अहं माधवी भगेन उपसंगम्य अन्यं कमपि न वदामि माधवी भगिनीमेव वदामि तदर्थमेव आचार्यम् अब्रवीत् तत्र अस्तु अस्तु राजा दुर्योधनः वचनम् अब्रवीत् किं कृत्वा इति भवति प्रथमं किं कृत्वा उपसंगम्य तद् पूर्वं दृष्ट्वा सः पश्यति प्रथमं दृष्ट्वा इति किं दृष्ट्वा पाण्डवानीकं दृष्ट्वा पाण्डवानीकं दृष्ट्वा कीदृशं पाण्डवानीकं व्यूढं सुव्यवस्थितं व्यूहरूपेण रचितम् इति अर्थः व्यूढं नाम व्यूहरूपेण महोदय भवान् प्रश्नं पृष्टवान् खलु अत्र दुर्योधनः अब्रवीत् तद् समाप्तं पाण्डव दृष्ट्वा इति प्रश्नं कथं भवति अत्र न तत्र आरम्भे अहं किं कृतवान् किं कृत्वा इति किं कृत्वा इति मम अन्वये अपि तत्र भिन्नप्रकाराः भवन्ति अहं किं करोमि मम शैली प्रथमं तु मूलवाक्यं किं तद् वयं गृह्णीमः अनन्तरं तत्र अन्यानि पदानि योजयामः तदा वयम् इतोपि सम्यक् रीत्या अवगन्तुं शक्नुमः इति मम चिन्तनं तथा तत्र दुर्योधनः आचार्यं वचनम् अब्रवीत् इति मूलवाक्यम् इति अहं चिन्तयामि इदानीम् अन्यानि पदानि तत्र योजनीयानि दृष्ट्वा इति अस्ति तत्र कथं योजयामः किं कृत्वा इति प्रश्नः तत्र दुर्योधनः किं कृत्वा आचार्यं वचनम् अब्रवीत् दुर्योधनः इदानीं तु कीदृशः इति वयं योजितवन्तः राजा दुर्योधनः दृष्ट्वा आचार्यं
वचनम् अब्रवीत्। पुनः कं दृष्ट्वा इति भवति, अथवा किं दृष्ट्वा इति अपि भवति, चिन्ता नास्ति। किम् अथवा कं, व्यूढः इति तत्र पुल्लिङ्गे भवति। सो तदर्थमेव अनीकमिति किं सैन् न न न न जानामि, परन्तु तत्र आनीकम् इति नपुंसकलिङ्गे स्यात् वा? आनीकं व्यूढं व्यूहः। महोदय, अहं चिन्तयामि दुर्योधनः व्यूढं पाण्डवानीकं दृष्ट्वा अब्रवीत् खलु, ततः एव बिकास् आफ् दट् वर्ड् इस् अतः एव पाण्डवानीकं व्यूढं प्रथमा विभक्ति इति अहं चिन्तयामि। प्रथमा विभक्ति इत्युक्ते किं भगिनि? कर्तृपदं कर्तृपदं न भवति। कर्तृपदम् एकमेव, दुर्योधनं। यथा क्रियापदं तथा कर्तृपदम् एकमेव भवति। One more clue, Sirisha, अत्र त्वान्तवा तत् पदमस्ति चेत् द्वितीया विभक्ति एव योजनीयं, तदपि अस्ति। We have that clue. दृष्ट्वा इति अस्ति किल, अस्ति चेत् द्वितीया विभक्ति पदमेव। तत्र इदानीं नपुंसकलिङ्गपदम् इति चिन्तयामः। किम् इति, किं दृष्ट्वा पाण्डवानीकं दृष्ट्वा, कीदृशं पाण्डवानीकं दृष्ट्वा, व्यूढं पाण्डवानीकं दृष्ट्वा। राजा पाण्डवानीकम् इत्युक्ते पाण्डवानाम् आनीकं, तत्र सेना इति अर्थः। व्यूढम् इति सुव्यवस्थितं, व्यूहरूपेण रचितम् इति अर्थः। व्यूहरूपेण रचितम् इति अर्थः। अनीकम् अनन्तरं व्यूढम्। तत्र किम् उक्तवान् अहं? राजा दुर्योधनः व्यूढं पाण्डवानीकं दृष्ट्वा पुनः किं कृत्वा उपसंगम्य इति भवति। उपसंगम्य इत्युक्ते संगच्छते। उप इति अपि अस्ति, सम् इति अपि अस्ति, गम् इति धातुः, लबन्तम् उपसर्गः अस्ति इति कृत्वा तदर्थम् उपसंगम्य इत्युक्ते समीपं गत्वा इति अर्थः। समीपं गच्छति, तेन सह मिलति इति अर्थः। तत्र उपसंगच्छते इत्युक्ते केवलं मिलति इत्युक्ते किं? गच्छति, तं पश्यति, ऐ काण्टाक्ट् करोति इत्यादिकं। तत्र मिलति इति। मिलति इत्युक्ते केवलं सः गच्छति तिष्ठति इति नास्ति। सो मेलनं नाम सः गच्छति, तं पश्यति, अनन्तरं तेन सह किमपि वक्तुम् उद्युक्तः भवति इत्यादिकम्। इत्युक्ते उपसंगम्य। किं कृत्वा उपसंगम्य? कम् उपसंगम्य इति अपि प्रश्नः भवति। अहं पूर्वम् उक्तवान् आसम् कम् अब्रवीत् इति। तत् केवलं मूलवाक्यं किं भवितुम् अर्हति इति वक्तुमेव अत्र कम् उपसंगम्य इति वदामः। आचार्यम् उपसंगम्य इति। एकरीत्या आचार्यमिति तत्र प्रथमं यद् उक्तवान् अद्याहाररूपेणापि वयं स्वीकर्तुं शक्नुमः। आचारम् उपसंगम्य आचारमेव वदति इति, परन्तु तद् न आवश्यकं तत्र। महोदय, सो दुर्योधनः व्यूढं पाण्डवानीकं दृष्ट्वा आचार्यं वचनम् अब्रवीत्। अनन्तरं दुर्योधनः अगेन् किं कृत्वा पाण्डवानीकं व्यूढं पाण्डवानीकम् आचार्यं वचनम् अब्रवीत्? किं कृत्वा उपसंगम्य? इदानीं पश्यतु, एवं वदामः। अब्रवीत्, कः अब्रवीत्? दुर्योधनः अब्रवीत्, अस्तु वा? कीदृशः दुर्योधनः अब्रवीत्? राजा दुर्योधनः अब्रवीत्। राजा दुर्योधनः किं कृत्वा अब्रवीत्? नाम किम् अब्रवीत्? वचनम् अब्रवीत्। क्षम्यताम्, आरम्भे एव आचार्यम् अब्रवीत्। अब्रवीत्, कः अब्रवीत्?
दुर्योधनः अब्रवीत् दुर्योधनः किम् अब्रवीत् दुर्योधनः वचनम् अब्रवीत् अस्तु वा तत् पर्याप्तं कीदृशः आचार्यम् अत्र न योजयामः अस्तु वा कीदृशः दुर्योधनः वचनम् अब्रवीत् राजा दुर्योधनः वचनम् अब्रवीत् राजा दुर्योधनः किं कृत्वा वचनम् अब्रवीत् राजा दुर्योधनः दृष्ट्वा वचनम् अब्रवीत् राजा दुर्योधनः किं दृष्ट्वा वचनम् अब्रवीत् राजा दुर्योधनः पाण्डवानीकं दृष्ट्वा वचनम् अब्रवीत् राजा दुर्योधनः कीदृशं पाण्डवानीकं दृष्ट्वा वचनम् अब्रवीत् राजा दुर्योधनः व्यूढं पाण्डवानीकं दृष्ट्वा वचनम् अब्रवीत् राजा दुर्योधनः व्यूढं पाण्डवानीकं दृष्ट्वा पुनः किं कृत्वा वचनम् अब्रवीत् उपसंगम्य इति भवति कम् उपसंगम्य आचार्यम् उपसंगम्य इति भवति अनन्तरं तत्र पदद्वयम् इतोपि अवशिष्टं भवति पदद्वयं किं तु इति एकं पदं तदा इति क्षम्यताम् एकः प्रश्नः सो राजा कम् अब्रवीत् राजा आचार्यम् अब्रवीत् कुत्रापि लिखति चेत् सम्यक् नास्ति वा चिन्ता नास्ति परन्तु तत्र प्रायः उपसंगम्य इति पदमस्ति उपसंगम्य इति पदं भवति किल उपसंगम्य इति तत्र उपसंगम्य इति कम् उपसंगम्य इति प्रश्नः भवति तत्र आचार्यम् इति तत् योजयामः तदर्थमेव आरम्भे न योजयामः आरम्भे योजयति चिन्ता नास्ति अत्र किं वक्तव्यम् अध्याहाररूपेण तत् स्वीकरणीयं यु हेव् टु टेक् द आचार्यम् इति द्विवारं तावदेव अवगतम् अवगतं महोदय धन्यवादः सो तदा इति अस्ति तु इति अस्ति किं कुर्मः तदा इत्युक्ते आरम्भे एव इति कदा इति तदा तदा इत्युक्ते इदानीं किं जातं इदानीं कौरवसेना अत्र अस्ति पाण्डवसेना अत्र अस्ति अनन्तरं तत्र सर्वे तत्र आगताः सन्ति आरम्भे एषः किं करोति दुर्योधनः एवं पश्यति पाण्डवानां व्यूढं पश्यति अनन्तरं तत्र सेनापतिः कः भीष्मः एव सेनापतिः इदानीम् आरम्भः किल भीष्मपर्व तत्र इदानीं सः किं करोति प्रथमं तु भीष्मं न वदति तत्रापि प्रश्नः अस्ति किमर्थं भीष्मं न वदति किमर्थं एषः भीष्मं प्रति गच्छति चेत् पुनः भीष्मः किमपि तर्जयति इत्यादिकं कृत्वा किं पृच्छति गच्छतु इति किमपि वदेत् इति कृत्वा सः जानाति आचार्यः द्रोणः तु एतस्य वचनं शृणोति तदर्थमेव सः आचार्यम् उपसङ्गच्छते अनन्तरं किमपि वक्तुम् इच्छति अवगतम् आम् अस्तु कृपया तदा वयम् अत्रापि स्थापितुं राजा दुर्योधनः व्यूढं पाण्डवानीकं दृष्ट्वा आचार्यम् उपसंगम्य तदा वचनम् अब्रवीत् तद् नास्ति तदपि भवितुम् अर्हति तदा इति आरम्भे एव तदा इति आरम्भे लिखामः एते किं लिखितवन्तः सन्ति कदा प्रश्नः अवसरं वा महोदय कदा अब्रवीत् इति अत्र तु सत्यम् अत्र तु पाठे तु कदा अब्रवीत् इति अस्ति तदा इति अस्ति इत्युक्ते यथा माधवी भगिनी उक्तवती तथा अन्ते एव तदा इति योजयामः अत्र इत्युक्ते पुस्तके तथा लिखितम् अनन्तरं तत्र तु इति कथं योजयामः तत्र दुर्योधनस्तु इति इत्युक्ते तत्र किमपि एकरीत्या तु अण्ड् तदा द्वयमपि एकरीत्या ततः अनन्तरं किं भवति अथवा किं क्रियते तादृशान् अर्थान् सामान्यतया ते सूचयन्ति तानि पदानि सूचयन्ति सो दुर्योधनस्तु
दुर्योधनः तु इति तत्र राजा दुर्योधनः तु व्यूढं पाण्डवानीकं दृष्ट्वा अनन्तरम् आचार्यम् उपसङ्गम्य इति भवति अस्तु वा सो इत्युक्ते एतस्य श्लोकस्य पूर्वं किमपि तत्र भवति किल तत्र पूर्वतनश्लोकः विस्मृतवान् एतत् द्वितीयः श्लोकः किल एषः प्रथमश्लोकः तु सत्यं सत्यम् एषः द्वितीयश्लोकः सो तत्र किम् अस्ति धर्मक्षेत्रे कुरुक्षेत्रे सो पाण्डवाः आगताः कौरवाः अपि आगताः तदा ते एवं परस्पर तत्र अभिमुखं तत्र तिष्ठन्ति तस्मिन् समये एषः किं करोति दुर्योधनस्तु तदा अथवा दुर्योधनस्तु व्यूढं पाण्डवानीकं दृष्ट्वा आचार्यम् उपसङ्गम्य तदा किमपि वचनम् अब्रवीत् इति अवगतम् आम् अस्तु तर्हि कृपया भवन्तः अस्मिन् सप्ताहे तत्र द्वितीयश्लोकः पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं च मूं तथैव अन्यः श्लोकः अपि अस्ति अत्र शूरा महेश्वास भीमार्जुन समायुधि अत्र विसर्गसन्धयः सन्धि अस्ति तदनुगुणं युधानो विराटश्च द्रुपदश्च महारथः शूराः विसर्गलोपः महेश्वासाः तत्रापि लोपः भीमार्जुनसमाः तत्रापि लोपः युधानो विराटश्च तत्र तु अन्यप्रकारेण विसर्गसन्धिः विराटश्च तत्र विसर्गस्य स्थाने चकारः द्रुपदश्च तत्रापि विसर्गस्य स्थाने चकारः एवं महोदय अत्र युधि प्रातिपदिकं किं महोदय युधि अत्र तत्र तु युधि इत्युक्ते युद्ध इत्येव तत्र युद्ध इति युधि युद्ध प्रथमाविभक्तिरूपं कथं भवति युद्ध अस्ति चेत् तत्र प्रायः अहमपि न जानामि द्रष्टव्यं दृष्ट्वा वदामि तत्र प्रायः तत्र अहं चिन्तयामि तत्र युद्ध इति भवति चेत् युद्धितेव भवति प्रथमा विभक्तौ किमर्थमित्युक्ते सामान्यतया हलन्त रूपाणि तथैव भवन्ति किल सो तदर्थमेव अहम् एवं करोमि तत्र दृष्ट्वा तत्र रूपं कथं भवति इति वदामि अस्तु तर्हि युधि अत्र सप्तमी विभक्ति वा सप्तमी विभक्ति सत्यं सत्यं युद्धे इति अर्थः अस्तु आम् आं महोदय तो तर्हि भवन्तः अस्मिन् सप्ताहे अवशिष्टस्य श्लोकद्वयस्य अन्वरचनां कुर्वन्तु एवमेव टेबल् लिखन्तु पञ्चकालं मीन् आरम्भे किञ्चित् किं कुत्र गच्छति इति भ्रमः भवेत् परन्तु गच्छता कालेन भवन्तः सम्यक् अवगच्छन्ति एकः सुलभः मार्गः एषः अन्वयनिमित्तम् अस्तु तत्र मङ्गलश्लोकम् उक्त्वा समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः तत्र अग्रिम मङ्गलवासरे प्रायः भवन्तः अस्माकम् एतत् दृष्टवन्तः स्युः सूचनां प्रकटनं तत्र संस्कृतभारत्या श्री सत्यनारायणकथा तद् आधारीकृत्य एकं चलच्चित्रं निर्मितमस्ति एनिमेटेड् मूवी बेस्ड् आन् सत्यनारायणकथा तस्य लोकार्पणकार्यक्रमः भवति अग्रिमसप्ताहे इट्स् गेटिङ्ग् रिलीस्ड् तत्र इट्स् अबौट् 40-minute मूवी दट् वी हेव् क्रियेटेड् तत्र अग्रिमसप्ताहे चैत्रपूर्णिमा भवति किल तस्मिन् दिने तत्र वाशिङ्ग्टन् DC मध्ये अस्माकं कार्यालयः अस्ति किल पदम् इति भवनं सो पदभवने तत् भवति कार्यक्रमः सायङ्काले
भवन्तः गन्तुं शक्नुवन्ति चेत् गच्छन्तु न्यूजर्सी मध्ये ये सन्ति भवत्यो दूरम् अस्ति जानामि परन्तु प्रभाते तत्र गन्तुं शक्नुवन्ति चेत् अत्र संसारं त्यक्त्वा गच्छामि अहं संसारमपि नयतु सः वर्क् फ्रम् होम् सः मङ्गलवासरे अस्ति तत्र वीक् डे किल महोदय तदर्थमेव अनन्तरं तत्र भवतां मित्राणि सन्ति चेत् वर्जीनिया मध्ये वदन्तु समीपे चेत् गच्छन्तु आल्डी वर्जीनिया तत्र भवति IID एर्पोर्ट् तः about 25 minutes समीपे एव अस्तु मिलामः शुभम् धन्यवादः महोदय मिलामः